अध अरुणोपनिषत् इमानुकं भुवनाशेषधेय इंद्रश्च विश्वे च देवाः यज्ञं च नस्त्वं च प्रजां च आदित्यै इन्द्रः सशेषधातो आदित्यैः इन्द्रः सगणो मरुद्भिः अस्माकं भूत्सविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादेन सुखनिधनाम् प्रतिमुञ्चस्व स्वां पुरौ मरीचयः स्वां भुवाः ये शरीराण्यकल्पयन् ते देहं कल्पयन्तो मा च ते ख्या अस्मतीरिषतो उत्तिष्ठतमा स्वस्थ अग्निमिच्छध्वं भारता राज्ञः सोमस्य तृप्तासः सूर्येण सयुषो सशो सुवासाः अष्टाचक्रानवद्वारा देवानां पुरयोज्या तस्यां हिरण्मयः कोशः स्वर्गलोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्कीर्तिं प्रजां दधुः बिभ्राजमानां हरिणीं यशेषा परिवृतां पुरं हिरण्मयीं ब्रह्म विवेशा पराजिता पराङ्गेत्यद्यामयी पराङ्गेत्यनाशके इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्द्रयते यज्जोषिद्यत्पतिव्रता अरिष्टं यत्किञ्चत् क्रियते अग्निस्तदनुवेधते अश्रुतासश्रुतासश्च यज्वानो येष्वयज्विनः स्वर्यन्तो नाप्येक्षन्ते इंद्रमग्निं च ये विदुः सिकता इव संयते रश्मिभिः समुदितारः अस्मालोकाद्मुष्माश्च ऋषिभिरदातु पृश्निभिः ओम शान्ति शान्ति शान्तिः। नमः ओम रवये नमः ओम सूर्याय नमः ओम भानवे नमः ओम कघाय नमः ओम पूष्णे नमः ओम हिरण्यगर्भाय नमः ओम मरीचे नमः ओम आदित्याय नमः ओम सवित्रे नमः ओम अर्काय नमः ओम भास्कराय नमः